वृक्षेभ्यो नमो नमः वृक्षेभ्यो नमः हरिकेशेभ्यो वृक्षेभ्यो नमो नमः वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेश नमो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः शेभ्यो नमो नमो हरिकेशेभ्यो हरिकेशेभ्यो नमस्ताराय ताराय शेभ्यो हरिकेशेभ्यो नमस्ताराय शेभ्य इति हरि केशेभ्यः नमस्ताराय ताराय नमो नमस्ताराय नमो नमस्ताराय नमो नमस्ताराय नमो ताराय नमो नमस्ताराय ताराय नमः शंभवे शंभवे नमस्ताराय ताराय नमः शंभवे नमः शंभवे शंभवे नमो नमः शंभवे च शंभवे नमो नमः शंभवे च शंभवे च शंभवे शंभवे च मयो भवे च शंभवे शंभवे च मयो भवे शंभव इति शंभवे चमया भवे मया भवे चमया भवे चमया भवे चमया भवे च मया भवे चमया भवे मया भवे च नमो नमश्च मया भवे च नमः मया भव इति मयः भवे च नमो नमश्च च नमः शंकराय शंकराय नमश्च च नमः शंकराय कराय शंकराय नमो नमः शंकराय च शंकराय नमो नमः शंकराय च शंकराय च शंकराय शंकराय च मयस्कराय मयस्कराय च शंकराय शंकराय च मयस्कराय शंकरायेति शंकराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय च नमः मयस्करायेति मयः कराय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय अग्निर्वसुचिर्भव आदित्या इव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्मायुरायुर्भव आयुरायुर्भव अमाय होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रेणैवास्मै राष्ट्रमेव भवत्यात्मने होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रं प्रजा राष्ट्रं पशवो राष्ट्रं यच्छ्रेष्ठो भवति राष्ट्रेणैव राष्ट्रमवरुन्धे वसिष्ठः समानानाम् ग्राम कामाय होतव्या राष्ट्रं वै राष्ट्रभृतो राष्ट्रकोश जातानवरुन्धे ग्रामे बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः